धातो रोगानुत्पादनीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। वेगान्न धारयेद्वात विन्मूत्रक्षवतृक्षुधाम् निद्राकाशश्रमश्वास जृम्भाश्रुच्छर्दिरेतसाम् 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 अधोवातस्य रोधेन गुल्मोदावर्तरुक्लमाः वातमूत्रशकृत्संग दृष्ट्यग्निवध हृद्गदाः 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 शकृतः पिण्डिकोद्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तः हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्च मया स्मृताः शकृतः पिण्डिकोद्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्च मया स्मृताः सकृतः पिण्डिकोद्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्च मया स्मृताः सकृतः पिण्डिकोद्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्च मया स्मृताः अंगभंगाश्मरीबस्ति मेढवंशनवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगास्तदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनं बस्ति कर्म च अंगभंगाश्मरीबस्ति मेढवंशनवेदनाः
अङ्गभङ्गाश्मरीवस्तिमेढ्रवंशणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगास्तदौषधम् मूत्रस्य रोधात् पूर्वे च प्रायो रोगास्तदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनं वस्तिकर्म च वर्त्यभ्यङ्गावगाहाश्च स्वेदनं वस्तिकर्म च अङ्गभङ्गाश्मरीवस्तिमेढ्रवंशणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगास्तदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनं वस्तिकर्म च अङ्गभङ्गाश्मरीवस्तिमेढ्रवंशणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगास्तदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनं वस्तिकर्म च अन्नपानं च विड्ढेदि विड्रोधोत्थेषु यक्ष्मसु अन्नपानं च विड्ढेदि विड्रोधोत्थेषु यक्ष्मसु अन्नपानं च विड्ढेदि विड्रोधोत्थेषु यक्ष्मसु मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः उद्गारस्यारुचिः कम्पः विबन्धो हृदयोरसोः आध्मानकासहिद्माश्च हिद्मावत्तत्र भेषजम् उद्गारस्यारुचिः कम्पो विबन्धो हृदयोरसोः आध्मानकासहिद्माश्च हिद्मावत्तत्र भेषजम् उद्गारस्यारुचिः कम्पो विबन्धो हृदयोरसोः आध्मानकासहिद्माश्च हिद्मावत्तत्र भेषजम् उद्गारस्यारुचिः कम्पो विबन्धो हृदयोरसोः आध्मानकासहिद्माश्च हिद्मावत्तत्र भेषजम् शिरोर्तीन्द्रियदौर्बल्य मन्यास्तम्भार्दितं श्रुतेः शिरोर्तीन्द्रियदौर्बल्य मन्यास्तम्भार्दितं श्रुतेः तीक्ष्णधूमाञ्जनाघ्राण
नावनार्कविलोकनैः प्रवर्तयेच्छ्रुतिं सक्ताम् स्नेहस्वेदौ च शीलयेत् तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयेच्छ्रुतिं सक्ताम् स्नेहस्वेदौ च शीलयेत् तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयेच्छ्रुतिं सक्ताम् स्नेहस्वेदौ च शीलयेत् तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयेच्छ्रुतिं सक्ताम् स्नेहस्वेदौ च शीलयेत् शोषाङ्गसादबाधिर्य सम्मोहभ्रमहृद्गदाः तृष्णाया निग्रहात्तत्र शीतः सर्वो विधिर्हितः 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 अङ्गभङ्गारुचिग्लानि कार्श्यशूलभ्रमाः क्षुधः तत्र योज्यं लघुस्निग्धम् उष्णमल्पं च भोजनम् अङ्गभङ्गारुचिग्लानि कार्श्यशूलभ्रमाः क्षुधः तत्र योज्यं लघुस्निग्धमुष्णमल्पं च भोजनम् अङ्गभङ्गारुचिग्लानि कार्श्यशूलभ्रमाः क्षुधः तत्र योज्यं लघुस्निग्धमुष्णमल्पं च भोजनम् अङ्गभङ्गारुचिग्लानि कार्श्यशूलभ्रमाः क्षुधः तत्र योज्यं लघुस्निग्धमुष्णमल्पं च भोजनम् निद्रायामोहमूर्धाक्षि गौरवालस्य जृम्भिकाः अङ्गमर्दश्च तत्रेष्टः स्वप्नः संवाहनानि च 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 कासस्य रोधात् तद्वृद्धिः श्वासारुचिहृदामयाः शोषो हिग्मा च कार्योऽत्र
कासः सुतरां विधिः कासः सुतरां विधिः कासस्य रोधात् तद्वृद्धिश्वासा रुचिहृदामयाः कासस्य रोधात् तद्वृद्धिश्वासा रुचिहृदामयाः शोषो हिद्मा च कार्योऽत्र कासः सुतरां विधिः शोषो हिद्मा च कार्योऽत्र कासः सुतरां विधिः कासस्य रोधात् तद्वृद्धिश्वासा रुचिहृदामयाः शोषो हिद्मा च कार्योऽत्र कासः सुतरां विधिः कासस्य रोधात् तद्वृद्धिश्वासा रुचिहृदामयाः शोषो हिद्मा च कार्योऽत्र कासः सुतरां विधिः गुल्महृद्रोगसम्मोहाः गुल्महृद्रोगसम्मोहाः श्रमश्वासाद्विधारितात् श्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः वातघ्नश्च क्रियाक्रमः गुल्महृद्रोगसम्मोहाश्रमश्वासाद्विधारितात् गुल्महृद्रोगसम्मोहाश्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः गुल्महृद्रोगसम्मोहाश्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः गुल्महृद्रोगसम्मोहाश्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः जृम्भायाः क्षववद्रोगाः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधिः सर्वश्चानिलजिद्विधिः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधिः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधिः पीनसाक्षिशिरो हृद्रुक् पीनसाक्षिशिरो हृद्रुक् मन्यास्तम्भारुचिभ्रमाः मन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतस्तत्र सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः स्वप्नो मद्यं प्रियाः कथाः पीनसाक्षिशिरो हृद्रुं मन्यास्तम्भारुचिभ्रमाः पीनसाक्षिशिरो हृद्रुं मन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः पीनसाक्षिशिरो हृद्रुं मन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः पीनसाक्षिशिरो हृद्रुं मन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः विसर्पकोठकुष्ठाक्षि विसर्पकोठकुष्ठाक्षि कण्डूपाण्ड्वामयज्वराः कण्डूपाण्ड्वामयज्वराः सकाशश्वासहल्लास सकाशश्वासहल्लास व्यङ्गश्वयथवो वमेः व्यङ्गश्वयथवो वमेः विसर्पकोठकुष्ठाक्षि कण्डूपाण्ड्वामयज्वराः विसर्पकोठकुष्ठाक्षि कण्डूपाण्ड्वामयज्वराः सकाशश्वासहल्लास व्यङ्गश्वयथवो वमेः सकाशश्वासहल्लास व्यङ्गश्वयथवो वमेः विसर्पकोठकुष्ठाक्षि कण्डूपाण्ड्वामयज्वराः सकाशश्वासहल्लास व्यङ्गश्वयथवो वमेः विसर्पकोठकुष्ठाक्षि कण्डूपाण्ड्वामयज्वराः सकाशश्वासहल्लास व्यङ्गश्वयथवो वमेः गण्डूषधूमानाहाराः गण्डूषधूमानाहाराः रूक्षं भुक्त्वा तदुद्वमः रूक्षं भुक्त्वा तदुद्वमः
व्यायामश्रुतिरस्रस्य व्यायामश्रुतिरस्रस्य शस्तं चात्र विरेचनम् शस्तं चात्र विरेचनम् सक्षारलवणं तैलम् सक्षारलवणं तैलम् अभ्यङ्गार्थं च शस्यते अभ्यङ्गार्थं च शस्यते गण्डूषधूमानाहारा रूक्षं भुक्त्वा तदुद्वमः गण्डूषधूमानाहारा रूक्षं भुक्त्वा तदुद्वमः व्यायामश्रुतिरस्रस्य शस्तं चात्र विरेचनम् व्यायामश्रुतिरस्रस्य शस्तं चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते गण्डूषधूमानाहारा रूक्षं भुक्त्वा तदुद्वमः व्यायामश्रुतिरस्रस्य शस्तं चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते गण्डूषधूमानाहारा रूक्षं भुक्त्वा तदुद्वमः व्यायामश्रुतिरस्रस्य शस्तं चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते शुक्रात् तत्स्रवणं गुह्य शुक्रात् तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः वेदनाश्वयथुज्वराः हृद्व्यथा मूत्रसङ्गाङ्ग हृद्यथा मूत्रसङ्गाङ्ग भङ्गवृद्ध्यश्मषण्ढताः भङ्गवृद्ध्यश्मषण्ढताः शुक्रात् तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः शुक्रात् तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः हृद्व्यथा मूत्रसङ्गाङ्ग भङ्गवृद्ध्यश्मषण्ढताः हृद्यथा मूत्रसङ्गाङ्ग भङ्गवृद्ध्यश्मषण्ढताः शुक्रात् तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः हृद्व्यथा मूत्रसङ्गाङ्ग भङ्गवृद्ध्यश्मषण्ढताः शुक्रात् तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः हृद्यथा मूत्रसङ्गाङ्ग भङ्गवृद्ध्यश्मषण्ढताः ताम्रचूडसुराशालि ताम्रचूडसुराशालि बस्त्यभ्यङ्गावगाहनम् बस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरैः सिद्धम् बस्तिशुद्धिकरैः सिद्धम् भजेत् क्षीरं प्रिया स्त्रियः भजेत् क्षीरं प्रिया स्त्रियः ताम्रचूडसुराशालि बस्त्यभ्यङ्गावगाहनम् ताम्रचूडसुराशालि बस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रिया स्त्रियः बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रिया स्त्रियः ताम्रचूडसुराशालि बस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रिया स्त्रियः ताम्रचूडसुराशालि बस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रिया स्त्रियः त्रिक्षूलार्तं त्यजेत् क्षीणम् त्रिक्षूलार्तं त्यजेत् क्षीणम् विड्वमं वेगरोधिनम् विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः वेगोदीरणधारणैः त्रिक्षूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् त्रिक्षूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः त्रिक्षूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः त्रिक्षूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः निर्दिष्टं साधनं तत्र
निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् युञ्जीतातोऽनुलोमनम् निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् धारयेत्तु सदा वेगान् धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च हितैषी प्रेत्य चेह च लोभेर्ष्याद्वेषमात्सर्य लोभेर्ष्याद्वेषमात्सर्य रागादीनां जितेन्द्रियः रागादीनां जितेन्द्रियः धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्ष्याद्वेषमात्सर्य रागादीनां जितेन्द्रियः लोभेर्ष्याद्वेषमात्सर्य रागादीनां जितेन्द्रियः धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्ष्याद्वेषमात्सर्य रागादीनां जितेन्द्रियः धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्ष्याद्वेषमात्सर्य रागादीनां जितेन्द्रियः च यथा कालम् यतेत च यथा कालम् मलानां शोधनं प्रति मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि अत्यर्थसञ्चितास्ते हि क्रुद्धास्युर्जीवितच्छिदः क्रुद्धास्युर्जीवितच्छिदः यतेत च यथा कालं मलानां शोधनं प्रति यतेत च यथा कालं मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि क्रुद्धास्युर्जीवितच्छिदः अत्यर्थसञ्चितास्ते हि क्रुद्धास्युर्जीवितच्छिदः यतेत च यथा कालं मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि क्रुद्धास्युर्जीवितच्छिदः यतेत च यथा कालं मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि क्रुद्धास्युर्जीवितच्छिदः दोषाः कदाचित् कुप्यन्ति दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धाः ये तु संशोधनैः शुद्धाः न तेषां पुनरुद्भवः न तेषां पुनरुद्भवः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः यथा क्रमं यथा योगं
यथा क्रमं यथा योगम् अत ऊर्ध्वं प्रयोजयेत् अत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि ऋष्ययोगांश्च कालवित् ऋष्ययोगांश्च कालवित् यथा क्रमं यथा योगमत ऊर्ध्वं प्रयोजयेत् यथा क्रमं यथा योगमत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि ऋष्ययोगांश्च कालवित् रसायनानि सिद्धानि ऋष्ययोगांश्च कालवित् यथा क्रमं यथा योगमथ ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि ऋष्ययोगांश्च कालवित् यथा क्रमं यथा योगमत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि ऋष्ययोगांश्च कालवित् भेषजक्षपिते पथ्यम् आहारैर्बृंहणं क्रमात् शालिषष्टिकगोधूम मुद्गमांसघृतादिभिः भेषजक्षपिते पथ्यमाहारैर्बृंहणं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिभिः भेषजक्षपिते पथ्यमाहारैर्बृंहणं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिभिः भेषजक्षपिते पथ्यमाहारैर्बृंहणं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिभिः हृद्यदीपनभैषज्य संयोगाद्रुचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नान निरूहस्नेहवस्तिभिः हृद्यदीपनभैषज्य संयोगाद्रुचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नान निरूहस्नेहवस्तिभिः हृद्यदीपनभैषज्य संयोगाद्रुचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नान निरूहस्नेहवस्तिभिः हृद्यदीपनभैषज्य संयोगाद्रुचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नान निरूहस्नेहवस्तिभिः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यम् वृषतां दैर्घ्यमायुषः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः ये भूतविषवाय्वग्नि शतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः ये भूतविषवाय्वग्नि शतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः
रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः ये भूतविषवाय्वग्निक्षतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः ये भूतविषवाय्वग्निक्षतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानम् सद्वृत्तस्यानुवर्तनम् त्यागः प्रज्ञापराधानामिन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानम् सद्वृत्तस्यानुवर्तनम् त्यागः प्रज्ञापराधानामिन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानम् सद्वृत्तस्यानुवर्तनम् त्यागः प्रज्ञापराधानामिन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानम् सद्वृत्तस्यानुवर्तनम् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनम् भूताद्यस्पर्शनोपायः निर्दिष्टश्च पृथक् पृथक् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनम् भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनम् भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनम् भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अनुत्पत्त्यै समासेन विधिरेषः प्रदर्शितः निजागन्तुविकाराणाम् उत्पन्नानाम् च शान्तये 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 शीतोद्भवम् दोषचयम् वसन्ते विशोधयन् ग्रीष्मजमभ्रकाले घनात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु शीतोद्भवम् दोषचयम् वसन्ते विशोधयन् ग्रीष्मजमभ्रकाले घनात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु शीतोद्भवम् दोषचयम् वसन्ते विशोधयन् ग्रीष्मजमभ्रकाले घनात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु
शीतोद्भवं दोषचयं वसन्ते विशोधयन् ग्रीष्मजमभ्रकाले खानात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु नित्यं हिताहारविहारसेवी नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावान् दाता समः सत्यपरः क्षमावान् आप्तोपसेवी च भवत्यरोगः आप्तोपसेवी च भवत्यरोगः नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने रोगानुत्पादनीयो नाम चतुर्थोऽध्यायः।